श्री श्री गुर्वष्टकम् संसार दावा नललीढ़लोक त्राणाय कारुण्य घना घनात्वं प्राप्तस्य कल्याण गुणार्णवस्य वंदे गुरुः श्री चरणारविन्दम् महाप्रभुः कीर्तन नृत्य गीत वादित्रमाद्यान् मनसोरसेन रोमाञ्चकम्पाश्रुतरङ्गभाजो वन्दे गुरुः श्रीचरणरविन्दम् श्रीविग्रहाराधननित्यनाना शृङ्गारतन्मन्दिरमार्जनादौ युक्तस्य भक्तांश्च नियुञ्जतोऽपि वन्दे गुरुः श्रीचरणरविन्दम् चतुर्विदः श्रीभगवत्प्रसाद स्वादन्न तृप्तान् हरिभक्तसङ्घान् कृत्वैव तृप्तिं भजतः सदैव वन्दे गुरुः श्रीचरणरविन्दम् श्रीराधिका माधवयोरपार माधुर्यलीला गुणरूपनाम्नाम् प्रतीक्षणास्वादनलोलुपस्य वन्दे गुरुः श्रीचरणरविन्दम् निकुञ्जयूनो रतिकेलिसिद्ध्यै यायालिभिर्युक्तिरपेक्षणीया तत्रादिदाक्षादतिवल्यवश्य वन्दे गुरुः श्रीचरणरविन्दम् साक्षाद्धरित्वेन समस्तशास्त्रै रक्तस्तथा भाव्यत एव सद्भिः किन्तु प्रभोर्यः प्रिय एव तस्य वन्दे गुरुः श्रीचरणरविन्दम् यस्य प्रसादाद् भगवत्प्रसादो यस्या प्रसादान्न गतिः कुतोऽपि धायंस्तवंस्तस्य यशस्त्रिसन्ध्यां वन्दे गुरुः श्रीचरणरविन्दम्।